सांगतोप्या यस्मत् पुंडरीकाक्ष सवाभ्यन्तरश्रुतिः पुंडरीकाक्षाय नमः पुंडरीकाक्षाय नमः एकदन्ताय नमः कपिलाय नमः गजगन्धिकाय नमः लंबोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपतये नमः धूमकेतवे नमः वनस्पतिरसोद्भूतो गन्धाढ्यो गन्धो तमहाग्रेसरं गुहेरां याद सच्चन्दर्देन पश्यञ्चामि नीलदीपणि अमृतमसमृतो स्वाहा प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे नमः नैवेद्यं कदलीफल नैवेद्यं निवेदयामि हवायामि आप्यायसमेते विश्वदस्सोमवर्ष चंद्रगम पृथिव्या उद्बुद्ध्यस्य आग्नेय प्रजागृहे बृहस्पति अधियदर्यो अलः बृहस्पति नमः बृहस्पतिगमावायामि शुक्रन्ते अन्यजस्यज्ञाः प्राग्भागे शुक्राय नमः शुक्रगमावायामि शमग्निरग्निराय नमः शयचगमावायामि कानचित्रावधूतेभ्यो एकमः भागाः नमः राहुग्रमावाय केतुं कर्णकेतवे पेशमर्या पेशसे समिषद्भयायदाः सचित्रचित्रञ्जितन्दमस्मै चित्रक्षत्रं वयोधां चन्द्रं नदिच्चाय च सोमाय लाय बुधाय च गुरुशुक्र शनिभ्यश्च राहवे केतवे नमः अचोदवस्त्रमवस्त्रकङ्कणं पिनाग्रक्षापि वस्त्रकङ्कणं लक्ष्मी नृसिंहस्य कृपाकटाक्षकङ्कणं करोमि दम्पत्य अभिवृद्धिकङ्कणं येन बद्धो बली राजा दानवेन्द्रो महाबलः नुपुटुवेट्टि एडम चेय्यगलु मध्यमिदं वातेन सगरेन रक्षा మీ డాడీ మంచిది జాష్ వైపు ముందు మా ఆయన ఊర్లోకి వచ్చిండు తర్వాత మేము ओम जातवेदसे सुनुवाम सोममरातीयतो निदहाति वेदः अच्छा ग्लास दिश शरटव सन परषद दुर्गा बलिजुष्टां दुर्गां देवीगुं शरणमहं प्रपज्ये सुतरसितरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्ति दुर्गानि विश्वा पुष्टबुद्धि बहुलान उर्वी भवतो कायतनिया इशम्यो विश्वानिनो दुर्गा जातवेदा सिन्धुर्ननावादुतादिवर्षि अग्ने अत्रिवन्मनसानो गृणानोऽस्माकं भोजवितातनूनां पृतनाजितकुं सामानमुग्रमग्निकुं हेयं परमात्सदस्तात्